अथ श्री बगला हृदयम् वन्देऽहं पगलां देवीं पीताम्भूषणभूषितां तेजोरूपामयीं देवीं पीता तेजस्वरूपिणीं गदां भ्रमणां भिन्नां भ्राम्भ्रू कुटीं भीषणाननां भीषयन्तीं भीमाशत्रुन् भजे भक्तशय्यां भव्यदां पूर्णचन्द्रासमानस्यां पीतगन्धानुलेपनां पीताम्बरपरिधानं पवित्रामाश्रयामहम्। ॐ पालयन्ती मनो पलं प्रसमीक्षा वनितले पीताचररतं भक्तं स्तं भवानीं भजाम्यहं पीतपद्मद्वयद्वन्द्वां चम्पकारण्यरोपिणीम् पीतावतं सम्परमं वन्दे पद्मजवन्दितां लसच्चारुसिञ्जत्समुज्झिरपादं लसत्स्वर्णकर्णावतं सञ्चितं स्वयं बलत्पीतचन्द्राननं चन्द्रावन्त्यं भजे पद्मजा दीडय सत्पादपदं सुपीताम्भया मालया पूतमन्त्रं परन्ते जपन्तो जयं संलभन्ते रणेरागरोषापलुतानं रिपुणमविपादे बलाद्वै रकृदातमातहं भरत्पीतां भास्वत्प्रभा हस्कराभं गदा गञ्जितामित्रागर्भागरिष्ठां गरीयो गुणागारागात्रं गुणाढ्यं गणेशादिगम्यं श्रये निर्गुणाढ्याम् जनाये जपन्त्युग्रबीजं जगत्सु परमा प्रत्याहन्ते स्मरन्तः स्वरूपं भवेत् पादेनं वाकमुखस्तं आद्ये जयो जायते जल्पतमाशु तेषां तव ध्याननिष्ठा प्रतिष्ठात्मा प्रज्ञावतं पादपद्मार्चने प्रेमयुक्तः प्रसन्ना नृपाः प्राकृताः पण्डिता वा पुराणादिगान्धासतुल्या भवन्ति नमामस्ते मातः कनकाकमनीयाङ्घ्रे जलजं बलद्विद्युत्पर्णाघनति मीराविध्वंसकरणं भवाब्धौ भग्नात्मोत्तरणकरणं सर्वशरणं प्रपन्नानां मातञ्जयति बगले दुःखदमनं ज्वलज्योत्सना रत्नाकरमणि विशङ्ककाख्या भवनं स्मरामस्ते धाम स्मर हर हरीन्द्रेन्तः प्रमुखैः अहोरात्रं प्रातः प्रणयन्नवनीयं सुविशदं परं पीतां कारं परिचितमणिद्वीपः वसनम् वदामस्ते मातः श्रुतिसुखाकरन्नामा ललितं लसन्मात्रावर्णं
जगते बगलेति प्रचरितं चलन् तिष्ठन्त पयमुपविशन्त पिशयनेन भीमो यच्छ्रेय दिवि दुरावलभ्यन् दिविषादं पदाचर्यां प्रीतिः प्रतिदिनमपूर्वा प्रभवतो यथा ते प्रसन्नयं प्रति बलमेक्षयं प्रणमताम् लपन्तमातरभवति मृतभक्तया भवतु नो दिशा तत्सत्भक्तिं भुवे भगवतां भूरि भवदां मम सकलरिपूर्णं भाकमुखे स्तम्भयश भगवतेरिपौरे भां कीलय प्रस्थतुल्यं प्यवसितमखलबुद्धिनाश्याश प्रगलभं मम कुरु बहुकारयं सत्कृपेऽम्बा प्रसीद व्रजतु मम रिपूर्णं सत्मनि प्रेतसंस्था कृतधृतगदया तान् घातित्वाशु रोषं सधनवसन्ना धन्यपद्मा तेषां प्रदह्या पुनरपि बगला स्वस्थानमायातु शीघ्रम् ॐ करधृतरिपुञ्जिभा पीडन वयग्रस्तं पुनरपि गदया तांस्ताडयन्तीं सुतन्तां प्रणतसुरगणानां पालिकां पीतवस्त्रं बहुबल बगलं पीतवस्त्रान्नमामः हृदय वचनकायै कुर्वन्तं भक्तिपुञ्जं प्रकटिता करुणाद्रं प्रीणते जलपीतिः धनमथा बहुधान्यं पुत्रपौत्राधिवृद्धिः सकलमपि किमेभ्यः देयमेवं त्वावश्यम् तव चरणा सरोजं सत्पदा सेभ्यमानान् द्रोहिण हरिहराद्यैर्त देवावृन्त्यैः शरण्यं मृदुमपि शरन्ते षण्मदं सूरीसेपायं व्ययमिह करवामो मातरेतत्पिधेयम् जय जय श्रीबगलामुखी भगवत्यै हृदयं स्तोत्रं भगवत्यै चरणारविन्द